राक्षसां कृत्वा घण्टारावं स्थितं चैव देवतास्तान्वेषु लाञ्छनं पृथ्वीत्रया धृता लोका देवी त्वं विष्णुना धृता त्वं च धारयमान् देवा पवित्रं कुरु सर्वदा इत्यासने संयुगपि विश्य अनन्ता सदा जनमः प्रणवस्य परब्रह्मा रुचिः देवी गायत्रीश्चन्दः मम अग्ने वर्चोभिहवेश्वस्तवयन्द्वेन्दानां स्तनवं पुषेम मह्यं नमन्तां प्रतिशश्चतस्तस्मयाध्यक्षेण प्रतनादजेम मम देवाभिहवे सन्तु सर्व इन्द्रावन्तो मरुतो विष्णुरग्निः मम अन्तरिक्षमृगोपमस्तु मह्यं वातः पवतां कामे अस्मिन् मजिदेवाद्रविणमाजिदन्तां मय्यासीनस्तु मजिदेवहूतिः देव्या होतारावलि सन्त पूर्वेरिष्टास्य कामतनुवासवीराः मह्यं जयन्तु मम यानि हव्याकोतिः सत्या मनसो मे अस्तु।